नमस्ते स्नेहितरे श्री श्रीधनदा उवाच देविदेवमुपागय्य नीलकण्ठं मम प्रियं कृपाय पार्वतीप्राहशङ्करं करुणाकरं श्रीदेव्य उवाच ब्रूहि वल्लभा साधूनां दरिद्राणां कुटुम्बिनां दरिद्रदलनोपायमञ्जसैव धनप्रदम् श्रीशिव उवाच पूजयन् महेश्वरः उचितं जगदम्बासि तव भूतानुकम्पाय ससीतं सानुजं रामं साञ्जनेयं सहानुगं प्रणम्य परमानन्दं महं स्तोत्रमुत्तमं धनदं श्रद्धदानानां सद्यः सुलभकारकं योगक्षेमकरं सत्यं सत्यमेव वचो मम पठन्तः पाठयन्तोऽपि ब्राह्मण्यरास्तिकोत्तमयि धनलाभो भवेदाशु नाशमेति दरिद्रता भूभवांशभवां बवाम्, भक्तिकल्पलतां शुभां प्रार्थयेत्थां यथा कामं कामधेनुस्वरूपिणीम् धनदे धनदे देवि दानशीले दयाकरे त्वं प्रसीद प्रसीदमहेशानि यदर्थं प्रार्थयाम्यहं धरामरप्रिये पूजिते सुदनं धार्मिके देहि यजमानाय सत्वरं रम्यरुद्र प्रिये रूपे रामरूपेरतिप्रिये शिकीसकमनोमूर्ते प्रणते मही दायिके सिद्धिसर्वार्थदायिके दिव्याम्बरदरे दिव्य दिव्यमाल्यनुशोभिते समस्तगुणसम्पन्ने सर्वलक्षणलक्षिते शरचन्द्रमुखे नीले नीलनीरजलोचने चञ्चरीकचमूचारु श्रीहार कुटिलालके मत्ते भगवती मातः कलकण्ठरवामृते हासवालोकनैर्दिव्यभ्रक्तचिन्तापरूपलावण्यतारुण्यकालुण्यगुणभाजने क्षणत्कं कणमञ्जिरे रसलीलकराम्बुजे रुद्रप्रकाशिते तत्ते धर्माधारे वदरालये प्रयत्नयजमानाय धनं धर्मैकसाधनं मातं मे विलम्बेन कृपाय करुणागारे प्रार्थितं कुरु मे शुभे वसुदारूपे वसुवासव वसुवासवन्दिते धनदे यजमानाय वरदे वरदा भव ब्रह्मण्यब्राह्मण्यः पूजय पार्वती शिवशङ्करे स्तोत्रं दरिद्रताव्याधिशमनं सुदनप्रदम् शिखरे शङ्करे श्रीदे प्रसीदमही किङ्करे पार्वतीश प्रसादेन सुरेशकिङ्करे ऋतं श्रद्धाय हे परिष्यन्ति पाठयिष्यन्ति भक्तितः सहस्रमायुतं लक्ष्यं धनलाभो भवेद्वं धनधाय नमस्तुभ्यं नितिपद्माधिपाय च भवन्तु ಸ್ವತ್ವ ಸಾಧಾನ್ಯ ಧನಧಾನ್ಯಾದಿ ಇತಿ ಶ್ರೀ ಧನಲಕ್ಷ್ಮೀ ಸ್ತೋತ್ರಂ ವಿಡಿಯೋ ಇಷ್ಟವಾದಲ್ಲಿ ಲೈಕ್ ಶೇರ್ ಆ್ಯಂಡ್ ಕಮೆಂಟ್ ಮಾಡಿ ಮುಂದಿನ ವಿಡಿಯೋಸ್ಗಳಿಗಾಗಿ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಧನ್ಯವಾದಗಳು